जय माता रानी की दोस्तों। तो आज हमारा प्राण प्रतिष्ठा का जो है आज अंतिम दिन है और अभी जो शुरुआत हो चुकी है आज के इस दिन की मातृ शक्ति के रूप में, और इसके बाद प्राण प्रतिष्ठा का कार्यक्रम पूरा होगा और अंत में हवन होगा और उसके बाद भंडारे का जो कार्यक्रम है वो पूर्ण रूप से यहाँ पे समाप्त हो जाएगा। तो आप सभी दोस्तों से मैं यही उम्मीद करता हूँ कि जय माता रानी और आप सभी जय। पश्चिमी और मध्य अनंताय नमः स्वाहा सप्तकृतमात्मकेभ्यो स्वाहा। ओम ओंकार बिंदु संयुक्तं नित्यं ध्यायेत योगिना कामदं मोक्षदं चैव ओंकाराय नमो नमः स्वाहा। ओम तद्वाजामि ब्रह्मणाबन्धमान सदा शास्त्रे यजमानो। पुष्प लेकर के हाथ जोड़िए, हाथ जोड़ लीजिए। ओम शशांकचक्रं सकिरीटकुण्डलं सपीतवस्त्रं शिरसेभ्यः ओम अस्मनेभ्यः ओम विश्वेभ्यो देवेभ्यः ओम पितृभ्यः ओम यक्षेभ्यः ओम भूतनागेभ्यः ओम सर्पेभ्यः ओम गन्धर्वेभ्यः ओम अप्सरोभ्यः। महाकालाभ्यां स्वाहा। ओम प्रजापतिभ्यः ओम दुर्गायै ओम विष्णवे ओम पितृभ्यः स्वाहा। ओम विश्वामित्राय ओम कश्यपाय ओम जमदग्नये ओम वशिष्ठाय ओम अत्रये ओम अरुंधत्ये ओम इंद्रे ओम कौमार्ये ओम वाराह्ये ओम ब्रह्माये ओम चामुंडाये ओम वैष्णव्ये ओम माहेश्वर्ये ओम वैनायक्ये ओम इंद्रादिलोकपालेभ्यः स्वाहा। एक चम्मच जल ले लीजिएगा। ध्याम समप्रभा मृगपति स्कंदस्थिता भीषणा कन्या विकरवालकेडविरसा हस्ताभिरा सेविता हस्ते शक्रगदासखेडविशिखा साभं गुणं सर्वमंगल मंगल्ये श्री सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते स्वाहा। ओम ऐं क्रीं क्रीं चामुंडाय विच्चे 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 ओम ऐं क्रीं क्रीं चामुंडाय विच्चे ओम ऐं क्रीं क्रीं चामुंडाय विच्चे। वास्तुदेवताभ्यो नमः। ओम वास्तुदेवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः स्वाहा। पितृदेवताभ्यो नमः। विष्णु नमः नमः परमात्मने पूर्वोच्चारित ग्रह गुणगण विशेषण विशिष्टायां देशकालो सांकीर्त्यः यजमान सकुटुम्बस्य सर्वेषां कल्पोक्त फलवाप्ति द्वारा श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मा स्वरूपिणी श्री दुर्गा देवी प्रीत्यर्थं कूष्माण्ड बलिदानं च करिष्ये। तदंगत्वेन पंचोपचार पूजये कूष्माण्ड बलये नमः। जलपादयोर्वाद्यं समर्पयामि। सर्वोपचारार्थे गन्धाक्षत पुष्पं समर्पयामि। नमो देव्यै महादेव्यै शिवायै सततं नमः। प्रकृते भद्रायै नियता प्रणता स्मता। ॐ इत्येन दुर्गा देवी पंचोपचारेण सम्पूज्य तत्पुरतः मुदङ्गमुखो बलिप्राङ्गमुखो च पीठे वस्त्रगुणितं कूष्माण्डं निधाय कूष्माण्डबलये नमः। इत्येन गन्धः पुष्पाणि पञ्चोपचारे सम्पूज्यः। ॐ खड्गाय नमः। खड्ग पे गन्धाक्षर कर दीजिएगा। ॐ वसुस्तुं मम भाग्यादवस्थितः प्रणमासि ततः सर्वरूपिणीं बलिरूपिणीं चण्डिका प्रतिदानेन धातुरापद विनाशना चामुण्डा बलिरूपाय बले तुभ्यं नमोऽस्तु ते। यज्ञार्थं बलया सृष्ट्या स्वयमेवा स्वयंभुवा अतस्त्वां चाध्यात्मध्यायस्वा यज्ञे मनो भवः। ततः शस्त्रं गन्धादीनां सम्पूज्य खड्गाय नमः। अभिमन्त्रयित ॐ ऐं ह्रीं श्रीं रसनातुं चंडिकाया सुरलो खड्ग को दाहिने हाथ में धारण कीजिए। ओम काली काली वज्रेश्वरी लोहदंडायै नमः। कूष्माण्डं छेदयित छेदवासेन विलोकयित तदश्चेम्बले ॐ ऐं ह्रीं कूष्माण्डायै नमः। बोले भगवती मैया की। तेने खड्गेन पुनः पञ्चभागान् कृत्वा पूतनायै बलिभागं निवेदयामि। चरक्णे बलिभागं निवेदयामि। हिदाये बलिभागं निवेदयामि। पापराक्षसे बलिभागं निवेदयामि। स्वाहा। स्वाहा। यत्पुरुषं वेदो बलिदाविकल्पयन्नामहं किमस्यासि किं बाहो किमो रूपादाउ चेते स्वाहा। कल्पयन्ता स्वाहा तत्पुरुषेण हविषा देवा जगदर्पदा सन्तोषा सीता चन्द्रिक्मन्मः शरद्धविः स्वाहा सप्ताशा सर्वनिधत्रहि सुखसमिदाकृताः देवा जगदर्पदा स्वाहा जगनेन यज्ञमय जगदेवासानि धर्माणि प्रथमान्यागन्ना देहनागं महिमानः सन्तनुपूर्वैषाद्याः सन्ति देवाः स्वाहा स्वाहा गन्धद्वारां दुरादृष्टां नृतपुष्टां सर्वभूतानां धाम्योपविस्मयं स्वाहा काममाकोतिपादं सत्यमश्रीमहि मन्दस्समयि श्रीश्रियताकसः स्वाहा कृतमेन प्रदाभूतामैषं बहुकर्तमा यं वासयमे कुले मातरं पद्ममारणे आपस्मृतकरणानि केतवस्मै गृहे देवी मातरं श्रियं वासयमे कुले स्वाहा आराध्रा पुष्करणे पुष्णे पिङ्गलां पद्ममारणे लक्ष्मीं जातवेदो मावः स्वाहा आराध्रायः करणे यस्मिं सुवर्णां भीममारणे लक्ष्मीं जातवेदो मावः स्वाहा कामावः जातवेदो लक्ष्मी पद्मकामणे स्वाहा ओम श्री ह्रीं श्री कमले कमलालये प्रसीद प्रसीद श्री ह्रीं श्री महालक्ष्मी स्वाहा इदं महालक्ष्मी इदं नमः ओम नमस्ते रुद्रमन्यवतोदयधवे नमः महाभूतये नमः स्वाहा याते रुद्रशिवादनोदघोरापापकाशने दयानुसर्वासन्तमया गिरिशन्ताविदाकसेहि स्वाहा ओम कूर्माय नमः पादयो पादयो दोनों पैरों पे। ओम वाराहाय नमः जंघयो जंघयो दोनों जांघों पे। ओम नरसिंहाय नमः हृदये हृदय हृदय पे। ओम रामाय नमः बाहुषु बाहुषु दोनों भुजाओं पे। ओम कृष्णाय नमः नाभ्यां नाभ्यां नाभि पे। ओम बौद्धाय नमः बुद्धो बुद्धो। कल्पिने नमः जानुने जांघों के पास जानुने। नमः वामकाट्यां बाईं कमर पे। अग्निकुष्ठाय नमः गुप्तस्थाने गुप्तस्थानों पे। अहिरात्राय नमः वृषणयोः वृषणयोः गुप्तस्थाने। आप्तोर्यामाय नमः पूर्वो पूर्वो पैरों जांघों के पास। सुदक्षिणे नमः जानो जांघों पे। उक्थाय नमः दक्षिण जंघाया दाहिनी जांघ पे। वाजपेयाय नमः वाम जंघाया दाईं जांघ पे। अतकृष्णवासाय नमः वाम बाहो बाईं भुजा पे। श्रोत्राम्ने नमः हस्तेषु दोनों हाथों पे। वशिष्ठेभ्यो नमः अंगुलीषु हाथों की उंगलियों पे। दर्शाय नमः पौर्णमासाय नमः नेत्रयो नेत्र दोनों आँखों पे। सर्विष्टेभ्यो नमः रोमकोपेषु सारे शरीर के रोम पे रोमकोपेषु। स्वाहाकाराय नमः वषट्काराय नमः स्तनयो स्तनयो स्तनों पे। पंचमहायज्ञेभ्यो नमः पादाङ्गुलीषु पैरों की अंगुलियों पे। आवनीयाय नमः मुखे मुखे मुँह पे। दक्षिण परम कृपा माँ भगवती की कृपा से घर में सुख शांति समृद्धि हो, शरीर स्वस्थ रहे, दीर्घायु हो। बोलिए नारायण भगवान। ओम तुम देवी तुम जगन्माता तुमेवासी वसुंधरा गायत्री तुम च सावित्री गंगया तुम च सरस्वती तृणानि भक्षयति नित्यम् अमृतं प्रपदे भ्रो भूत प्रेत विषये गवे नमः। पैर धुला दीजिएगा, दीजिए। गवे नमः पाद प्रक्षालनम्। अग्रपादाय नमः पृष्ठपादाय नमः पाद स्नानं समर्पयामि। फिर पुष्प लेकर के हाथ जोड़िए पैर धोने के पश्चात। ओम नमो विश्वमूर्तिभ्यो विश्वमातृभ्य एव च लोकाधिवासिनिभ्यः सारोगिणीभ्यो नमः। गाय के अंगों का पूजन कीजिएगा, सिंह के स्थान पर तिलक कीजिएगा। लक्ष्मया लोकपालानां साधीन वरदास्तु मे गोभूताय नमः। स्वधा त्वं च पितृमुख्याय स्वाहा च भुजां तथा सर्वपापा हरा देवी तस्मवाञ्छते ब्रह्मक्षणे। अक्षर चढ़ाइए। अक्षताश्च शुद्धाश्च कुङ्कुमार्का सुशोभना मया नीता प्रीतितार्थं गृहाण त्वं गवेश्वरी। पुष्पमाला माला पहना दीजिए। योजितं मया दीपं गृहाण देवी सर्वस्तिमिरापहं गोग्रास कुछ खिला दीजिए। ओम सुरभिस्तं जगन्माता नित्यं विष्णुपदे स्थिता गोग्रासं च मया दत्तं नैवेद्यं प्रपूजये। गन्धाक्षपुष्पे शृङ्गभूले ब्रह्मा विष्णुभ्यो नमः सर्वतीर्थेभ्यो नमः सर्वमध्ये महादेवाय नमः। फिर चावल छोड़िए। ललाटे गौरीदेवी नमः नासारहरेषणमुखाय नमः नासापटया कमलास्वराय नमः दन्ती सुवाय नमः। जिह्वायां मरणाय नमः। रोधाति यद प्रमदा सूर्य सोम क्रोध सोम्या गुरु शुक्र शनि सदा ग्रह सत्यामासुराः केतुसमनुता इंद्रो यक्ष्मो रक्षपासो वायुरुद्राधिपता ईशानोऽन्तस्ता ब्रह्मा सर्वे देवतर्पता मया सवित्रा लोकेषु रक्षुषे चतुर्भुजा महेशमयो साधुतृतमाशासुतिम् अनिर्वष्टा श्लोकर्गो गौतमो च मत्यो पुलस्ता पुलस्तमयता कश्यपं विश्वामित्रो भारद्वाजं भोजनमदकले देवां तेषां मुनिपुरुषां रन्दतां दुर्दास्ता ततो यज्ञ उपवीतं कण्ठावरोहणं कृत्वा परापदसुपूर्णा पुनरापद वशमेव वक्रेण वाहितमोर्जगं सदरतो स्वाहा। वसुधारा ओम हरे ओम सप्तद अग्नि समेधः सप्तजिह्वाः सप्तऋषयः सप्तधाम प्रियाणि सप्तहोताः सप्तध्यात्मा यजन्ति सप्तयोनिरस्वघृतेन स्वाहा। वसौ पवित्रमासि सहस्रारं वसौ पवित्रमासि सहस्रधारं देवस्ता पुरातु वसौ। नारायण भगवान की। अच्छा और ठीक चल हाँ और बोला हम तो गैर लग। अच्छा ना हम तो हमारे घर ये हम थे। हाँ अच्छा और बोलो जो यज्ञ के मुख्य मेहमान हैं वे सभी मात्र का संकल्प लीजिए। इन दिनों में यज्ञ के अंतर्गत बिल्कुल सही बात यदि कोई कमी रह गई हो तो इस पूर्ण पात्र के दान से वो अपूर्ति में पूर्ति हो और यह यज्ञ पूर्ण रूप से हम सभी के लिए फलीभूत हो। थोड़ा सा इनकी वीडियो बनाने के चक्कर में थोड़ा सा मिक्स हो जाता ना, थोड़ा सा इधर भी आ जाओ पंडित जी। हम जा रहे साउथ भी जय हो। हाँ ये बीरो खाल के हैं, चौथान के हैं लगता है, चौथान पट्टी वाले हैं। चौथान पट्टी के हैं। हाँ ये और मेन हमारे गुरु जी वो थे विनोद पंडित जी। हाँ हाँ वो सबसे पहले हमारे घर में आए थे। हाँ हाँ सब। चलो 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 बहुत बढ़िया है। जी सुना बलिया इंजना हम तो जो थोड़ा बहुत मैं बहुत पहले रहे पौड़ी में तो थोड़ा बहुत मैं ते आंचो पौड़ी भाषा बाकी है। पौड़ी में मिले रहो और 2 साल। अच्छा और अरे वाह बहुत बढ़िया। और 2 साल हो 2 साल। नाम क्या तुम्हारा? मेरा नाम दिलवर सिंह। ना ना मैं भी ये रहा वो टाइम पे रहते बहुत पहले, मतलब 2001 में। अच्छा। हाँ वो टाइम पे। हाँ ये ओम कृतस्य भवनाख्य कर्मणा न्यूनारिक्त दोष परिहारार्थं शांगता सिद्ध्यर्थं ब्राह्मण इदं पूर्णपात्रं सदक्षिणाकं तुभ्यं संप्रदत्ते यजमानो ब्रह्मा जी किधर भी है। तिलक लगा देंगे। बस चलिए साहब। संत सर्वदा। चलो आंगिरस्गोत्रोत्पन्नोऽहं यजमानस्य श्रीमान् अपना नाम धर्मपत्नी श्रीमती मीरा देव्याः तत्पुत्रः पुत्री बच्चों का नाम ले लीजिएगा। सपरिवारोऽहं सकुटुम्बोऽहं सभी का इस परिवार का सभी के लोगों का नाम स्मरण कीजिए। भगवती से प्रार्थना कीजिए कि हमने जो है श्रद्धा भाव से ये भूमि आपको समर्पित करी है, इससे हम सभी का कल्याण हो, घरों में सुख शांति समृद्धि हो। ओम शौना पृथिविनो भवान चिरा निवेशने गच्छानः सर्व समृताः भूम्यै नमः। स्मरण कर लीजिए। चावल करवा दो इसमें। नमः। चलिए रक्षा सूत्र दे अश्वत्थामा बलिर्व्यासो हनुमानस्य विभीषण कृपाचार्य परशुरामस्य सप्तैताञ्चरञ्जीविना मनोहरता शत्रूणां बुद्धिनाशस्तु मित्राणां मुनियस्तव। ॐ मन्त्रार्था सफला सन्तु भाग्यवती दीर्घायु भवः। माल्यादि भगवान जी के चरणों में इन्होंने जो है बहुत बढ़िया और पूरी दान जो है ये भूमि जो है ये इनके समर्पित है। हमें इजाजत है अभिषेक ठीक है। इसके बाद हमारे जो विश्वकर्मा स्वरूप इस मंदिर के मिस्त्री जी हैं, कृपया वो अगर हमारी आवाज सुन रहे हो तो अभिषेक जी अभिषेक विश्वकर्मा स्वरूप इस मंदिर के रचयिता अभिषेक जी खड़े दोनों। ओम my पवित्र पवित्रो वा सर्वावस्थां गतो अपि वा यस्मरे पुण्डरीकाक्षं शुभया विन्द्रस्वती आचम्य माधवाय नमः स्वाहा नारायणाय नमः स्वाहा गोविन्दाय नमो नमः। हस्तौ प्रक्षालन स्वकीय भागी तिलकम् ॐ गन्धद्वारान्तरा दृष्टां नित्यपृष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामयोपवहेशिय विश्वकर्मणे नमः। पर भी भगवती की कृपा दृष्टि सदैव बनी रहे। आप इसी प्रकार जो है सुंदर भगवान के देवालयों का निर्माण करें। बोलिए नारायण भगवान। भगवान की। सभी भक्त लोग आरती के लिए खड़े हो जाइए। ओम ठीक है, चलो। हाँ हाँ चल जाओ, चलो भाभी ऊपर चल जाओ। अरे आप चढ़ जाओ ना ऊपर, भाभी को बोला भाभी ऊपर। अरे ऊपर चढ़ जाओ ना आप ही, ऊपर चढ़ जाओ, ऊपर ऊपर चढ़ जाओ। हाँ ऐसे, हाँ अब पकड़ो, चलो। हाँ बस बस बस, बढ़िया बढ़िया बढ़िया, बहुत बढ़िया बहुत बढ़िया।